ॐ श्रीरामचन्द्राय नमो नमः। जिह्वां विद्यानिधि पातु, कण्ठं भरतवन्दितः, स्कन्धौ दिव्यायुधः पातु, भुजौ भग्नेशकार्मुकः, करौ सीतापतिः पातु, हृदयं जामदग्न्यजित्, मध्यं पातु करध्वंसी, नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटी पातु, सक्थिनी हनुमत्प्रभुः, ऊरू रघुत्तमः पातु, रक्षः कुलविनाशकृत्, जानुनी सेतुकृत् पातु, जङ्घे दशमुखान्तकः, पादौ विभीषणश्रीदः, पातु रामोऽखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत्, स चिरायुः सुखी पुत्री, विजयी विनयी भवेत्। पातालभूतलव्योमचारिणश्छद्मचारिणः, न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन्, नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगज्जयित्रैकमन्त्रेण रामनाम्ना विरक्षितं, यः कण्ठे धारयेत्तस्य करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत्, अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने रामरक्षामि मां हरः, तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम्, अभिरामस्त्रिलोकानां रामः श्रीमान् स नः प्रभुः। तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ, पुण्डरीकविशालाक्षौ चेरकृष्णाजिनाम्बरौ, फलमूलाशिनौ दान्तौ तापसौ